శాశ్వతా నమః శివాయ నమః స్థానవే నమః భవానీవే నమః భూతేశాయ నమః అనంతకాయ నమః ధరణీనాయ నమః శ్రీకంఠాయ నమః కాలాంతకాయ నమః శ్రవాయ నమః అగ్రాయ నమః భవాయ నమః ప్రగాయ నమః భీమాయ నమః మహాదేవాయ భారకాయ దేశామ విరోధేన బ్రహ్మకర్మ సమార్భేదోం భూం భువః భూం సువః భూం మహః వందనః వందవః ఓం సత్యం ఓం దత్సరవరేణ్యం భర్గో దేవస్వీమి ధ్యోజనప్రోధోమాపోర్జ్యోతిరసోమృతం భగోర్భవస్వరో మమ అనుకోండి యజమాన శ్రీవరీత్యముహూర్తే మహాశంభోరాగ్రజ ప్రవర్తమానస్య అద్య బ్రహ్మణ ప్రతిపరార్ధే శ్వేతవరాహకల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జుంబోద్వీపే భరతవర్షే భరతఖండే మేరోహలక్ష్మిభాగే శ్రీమహాక్షేత్రే కళ్యాణమండపే వల్లీశ్వరస్వామిదేవ్యవహారక్షిణాజనే వర్షదు శ్రావణమాసే శుక్లపక్షే అష్టమ్యాం వాసర వాసరస్తు బృహస్పతి వాసరే శుభనక్షత్రే శుభయోగే శుభకరణే మంగళ విశేష విశిష్టాయాం శుభౌ అశ్యుజమనస్య శ్రీమన్ శ్రీమద అస్మాకం అనుకోండి సహకుటుంబానాం సపుత్రే పౌత్రకాణం సబాంధవానాం ధైర్య విజయార్థం భాగవాప్యర్థం యే గ్రహా అరిష్టస్థానేషు స్థితః తేభ్య ప్రకాశమాన అతిశయ శుభ ఏకాదశస్థానవాప్యర్థం శ్రీవల్లీ దేవసేనాసమే సుబ్రహ్మణ్యేశ్వర స్వామి దేవత సంపూర్ణ అనుగ్రహాసిద్ధ్యర్థం వల్లే దేవధేనాస్మే సుబ్రహ్మణ్యేశ్వర స్వామి దేవతా లీలా కళ్యాణ తదంగ కలహారాధనం కరిషే కళసంగంధపుష్పాక్షేర్భ్యర్చ ఈశాన కలహస్యాగ్రే పూర్వే తత్పురుషస్త అఘోరో దక్షిణేజోజాతస్తు పశ్చిమే ఉత్తరే వామదేవస్య మధ్యే చ పరమేశ్వర సోభాగే ప్రాక్యుష్వాద్భాగాన్నే సద్రూపంగళాగాన్యోపంగళశుద్ధి మధ్యశ్రవానందరూపం ూడాణ్యావ్రాణావాపశవాపో నమాపోర్ధమావ సమ్రాణాపో విరాడావస్వరాడావచ్చాపో జ్యోతిగుష్యాపో యజోగుష్యావ సత్యమావ సర్వాదేవతాపో భూర్భవస్వరాపవో గంగే జమునే విష్ణే గోదావస్తే నర్మై సుందరస్మిధిం గురు ఆయాను దేవోదార్ధం దురదక్షేకారక్యాన్ సంరో స్మాక్షణ ప్రాణమిహనో దేహి భోగం జోక్పశ్యేమ సూర్యమచ్చరందేవస్వస్తి అమృతం వై ప్రాణామృతమావ ప్రాణానేవిధాస్తాన వైదే స్వామిన్ సర్వజగన్నాథయావత్పూజావధానకం తావత్వాడంబేస్మిన్ సన్నిధిం గురు స్థిరోభవారద భువా సుముఖో భవా సుప్రసన్నో భవా స్థిరాదనం శ్రీమహాగణాయ నమో నమః ధ్యాయామి ధ్యానం ధర్పదామి ఆవాహయామి ఆధనం ధర్పదామి సువర్ణరత్నహేమహాధనం ధర్పదామి పాదయోః పాద్యం ధర్పదామి హస్తయోః అర్ఘ్యం ధర్పయామి ఘేదాం ధర్పదామి స్నపయామి ఓం మాపోష్ఠామి యోహోస్థాన ఊర్జే ధాదన మహేరణాయ యజక్షుధేయో వశ్యవతమోరసస్తస్య భాజేహనః విశదీర్వ మాతరః స్మారంగమామ వైశిక్షుజాన్మధ ఆపోదనే ధాదనః శుద్ధోదర స్నానం అర్పజామి స్నానానందరం శుద్ధాజనం అర్పజామి అభివస్త్రాన్యర్షాభిదేనో సుఖా పూజమాన అభిచంద్రాభర్తవేనో హిణ్యాభ్యష్మాన్ సుఖనో దేవసోమ వస్త్రాద్భుక్తాన్ అర్పజామి యజ్ఞ యజ్ఞోక్షాంద్రాదృశాచపుష్టాంగీషిణీ ఈశ్వరేకం సర్వభూతానాందామహోపయే శ్రియం శ్రీగంధాన్ ధారయామి ఆజనే దేవరాజనే దూర్వారోహం విష్ణీ ప్రాచ పుండరీ గాంధముద్రస్య గ్రహ ఇమే అలంకరణార్థం ఆపణార్థం
नैवेद्यम ओम भोर भवस्वः ताम्बूलं भर्पयामि ताम्बूलानन्तरं शुद्धाजमनीं भर्पयामि नीराजम् ओं हिरण्यपात्रं मधो पूनन्दे भव्योधानिरेकधा ब्रह्मणमुपहरति एकधैवेजमानायुष्टेयोधाते कर्पूराणं नीराजं दर्शयामि नीराजानन्तरं शुद्धाजमनीं भर्पयामि नमः पार्वतीपदये हर महादेव सुमुखस्यैकदन्तशिवलोकजगन्निकः लम्बोदष्टवृक्षालोकनाधिपः धूमकेरुणाधिक्षपाण्डुरविचारणः श्रीमहागणाद्यमहासुवर्णदेवीमन्त्रपुष्पाञ्जलिर्पयामि मनसा आत्मदक्षिणोस्कारान् समर्पयामि यस्य स्मृत्यादनामोक्तिमः पूजाक्रियादिषु न्यूनधम्मोणायाम् मन्त्रहीनज्ञानभक्तिहीनादिव यत्पूजनं मया देव परिपूर्णन्दस्मिध्या नाम भगवान् सर्वा ेश्वरार्पणमस्तु महागणाधिपतिप्रसादं यजमानस्य सर्वधर्मं नामे शतमानं भवति सदा यः पुरुषश्चेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति महागणाधिपतिरनुग्रहप्रसादसिद्धिरस्तु यज्ञेन यज्ञवैन्देवास्तान् धर्मान् उधमान्यासन् निधास्तानमनरागमनाय पूर्वोक्ते वङ्गविशेषनिष्ठायां शुभो लीलाकल्याणमहोत्सवाख्यकर्मणि आदौ शागुणाद् मन्त्रान् वादयिष्ये ॐ अनुहवं परिहवं परिवादं परिक्षपं दुःस्वप्नं दुर्गं दद्विषद्भ्यादिहाम्यहम् अनुहोतं परिहोदकं शगुणे स्वस्तिदेस्तु वनस्पदे स्वस्ति मेस्तु वनस्पदे नमश्च कृत्सदेर्द्राज नमार्द्राज कृत्सदे कोष्ठमसनमस्तेऽस्तु मामाहिपुंसिः शिखसिनिसवज्रो नमस्तेऽस्तु मामाहिपुंसिः उद्गादेव शकुने धामकाधि ब्रह्मपुत्रैव सवने जुगुन्दते स्वस्तिनः शकुनेस्तु ॐ हां वार्धवानन्दगन्धाद नमः ॐ हां अनन्दासनाद नमः ॐ हां वृत्ताकाराद नमः ॐ हां गोडधूर्यप्रभाद नमः ॐ हां मण्यमण्डलाद नमः ॐ हां सौमण्डलाद नमः ॐ हां शक्तिमण्डलाद नमः इत्यासनपञ्चकं सम्पूज्य सुब्रह्मण्येश्वरस्वामिनः सुस्वागतम्पूर्य इमं मे वरुणश्रुतेहमज्जारुणया त्वामवस्युराजगे आपो वायुत्युतकमभिमन्त्र्य आपो वायुकं सर्वं विश्वाभूतान्यावः प्राणाव आवः पशवापो नमापो ऊर्ध्वमापः सम्राडापो विराडावः स्मराडावः छन्दागुष्यापो ज्योतिगुष्यापो यजोगुष्यापः सत्यमापः सर्वा देवता कलशोदकेन भोजयमन्दको सर्वो केश रुद्रस्तस्मै रुद्राजिनमस्तु रुद्रमावाहयामि स्थापयामि पूर्यामि वर्धने कलशोदकेन गौरीमादि गौरीमभ्यर्च्य गौरीमाशुलानक्षत्येकपदे द्विपदे सा चतुष्पदे अष्टापदे नवदे भुवदे सहस्राक्षरावरमे व्योमन् गौरीमावाहयान् स्थापना पूर्वोक्ते वङ्गनुषे धनुष्टायां शुद्धौ श्रीपरमेश्वरुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं
लीला कल्याण महोत्सवाख्ये कर्मणि आदौ कङ्कणयज्ञोपवेत देवतापूजां जगत्य तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः शृण्मुख प्रचोदयात् कङ्कणयज्ञोपवेत देवतापूजामे स्नपयामे ओम आपोष्ठामि ओ स्थान उजे धातना महेरणाय चक्षुषे यो अवश्यवतमोरुधस्तस्य भाग्ये देहनः उषदेव मानः स्पारङ्गमा वोयस्यक्षुजा युमः आपोदने धातनः दोदकस्नानमर्पयामि श्रीचन्दनमर्पयामि हरिद्रां कुङ्कुमविलेपनान्नमर्पयामि अक्षतैः पुष्पैः पूजयामि ओम भवाय देवाय नमः ओम शर्वाय देवाय नमः ओम ईशानाय देवाय नमः ओम पशुपतेर्देवाय नमः ओम मुद्राय देवाय नमः ओम मुक्राय देवाय नमः ओम भीमाय नमः नर्पजामे धूप देवान्द्रो शुधाजन नर्पजामे नैवेद्यम ओम भूर्भुवः स्वः तत्त्वम् भर्गो देवसुदेवः सत्यं वर्तेन परिहिञ्जामि अमृतस्तोर्दोपस्त्रणमधे उदरार्द्रमभावलनमेधामि ओम प्राणाय स्वाहा ओम पानाय स्वाहा ओम पानाय स्वाहा ब्रह्मध्यानमर्पयामि ताम्बूलं नर्पयामि नीराजनम ओम संभारं च गान्धभिश्रीर्यातनो गृहे लक्ष्मीराष्ट्रस्य जामुखे दयामासमोषजामधे कर्पूराणं नीराजनं दधयामि नीराजनानन्द्रो शुधानं नर्पयामि नमः पार्वती हृदये हर ताकि नमस्कार ्रवाक्षायाघवन्नन्दुन्मते आरावदन्यत्पुरुषं भृतं नत्ववारुणाशरभाय स्वामिन्यामूर्तस्मूर्तोऽस्मूर्तकाले सूर्यादीनान्नमानां ग्रहाणामत्यन्नानुकूल्यताफलभिद्भ्यस्तु विष्णोपवीतं परमं पवित्रं प्रावेर्यसहजं वरस्तादु आयुष्यमग्रियं ब्रह्मयज्ञोपवेदं बलमस्तु वेदः सूर्यादीनानुकूल्यबलभिद्धिरस्तु देवयोहवणराज्ञा सुब्रह्मण्येश्वरस्वाम्यार्घं मल्लिदेवधेनाधृतृधेन्द्रार्घ्या पश्यवोदरभरद्वादविस्तान्धगोतमाः अरुन्धदेवभिष्टौ ददामग्रह्म्यहं तान् बृहत्मन्देदमयः सुक्मन्ता ्राह्मणे निरावरणपुरानन्दोत्र सदाशिवशर्मणः पौत्राय चतुस्सागरपर्यन्तं गोब्राह्मणे ब्रह्मवदो निरावरणपुराणन्दभृगोत्राध्वस्य माहेश्वरशर्मणः पुत्राय चतुस्सागरपर्यन्तं गोब्राह्मणे ब्रह्मवदो निरावरणपुराणन्दभृगोत्राय चतुस्सागरपर्यन्तं गोब्राह्मणे ब्रह्मवदो अरानन्दचिदाकाशप्रवासदेवगोत्राध्वस्य विश्वम्बरशर्वणोऽनत्रीं चतुस्सागरपर्यन्तं गोब्राह्मणे ब्रह्मवदो अरानन्दचिदाकाशप्रवासदेवगोत्राध्वस्य कश्यपशर्मणः पुत्रीं
चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यं वदो परानन्दजिदाकाशप्रवासदेव गोत्रो भवेम् अखिलभुवनादीश्वरी श्रीवल्ली नाम्नी कन्यां चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यं वदो ौरवदामृग्यमञ्जार हिपुत्रोद्भवस्य यूधवशर चतुस्सागरपर्यन्तं गोब्राह्मणे भीष्मं वदो भार्गवशिवनपुण्वान् ओरवदामृग्यमञ्जार हिपुराणशीर्षगोत्रोद्भवस्य माधवशर्मणपौत्री चतुस्सागरपर्यन्तं गोब्राह्मणे भीष्मं वदो भार्गवशिवनपुण्वान् ओरवदामृग्यमञ्जार्य भार्गवशिवनपुण्वान् ओरवदामृग्यमञ्जारिपुर्वानन्दशिवसुगोत्रोद्भवीम् अखिलभुवनादीश्वरीं श्रीदेवसेनानाम्नीं कन्यां लीलाविलासमहोत्सवपूर्वकं प्रतिविवाहार्थं मम गृहमागतं सुब्रह्मण्येश्वरस्वामिनः मधुवर्केण पूजयिष्ये पादाय प्राह आपःपादावणेजनेभ्यन्दन्नाथयन्तु मे अस्मिन् कुले ब्रह्मवर्चस्य स्थाने नमो ब्रह्मण्यदेवाय गोब्राह्मणताय जगतिधाय सर्वाशङ्कराय नमो नमः मयि महो देवमभिमृशेत् मयि महो मय्यशो मयि इन्द्रियं वीर्यं त्रये विद्यायामाग्नद्वाभ्यां मन्त्राभ्यां वरो मधुवर्कमभिमन्त्रय त्रये विद्यायशो शेषसो यशो दातावरस्याञ्जलौ अपामेकदेशानीयमाने वरो विराजो दोहोऽसीदुर्जपेत् विराजो दोहोऽसि विराजो दोहमसि यमवद्याय विराज शेषं वरस्ताय नमानकं वरः समुद्रम् इत्यनुमन्त्रय युवं वस्त्राणि बीभसावधाधेयवोर्च्छिद्रामन्दवो हसर्गाः अवातिरदमृतान् विश्वर्तेन मित्रा वरुणा सजेधे हरित्रा गर्वनोगर इमा भवन्तु विश्वतः वृद्धा जमनवर्धजो युष्टा भवन्तु जुष्टयः आशाधानासोगुणसम्प्रागुणसौभाग्यं तनुम् अग्नेरणोवृता भूत्वा सन्नः केशवृतायकम् शुभिकेशिरारोह शोभयन्ति मुखं मुना मुखको हिमशोभय भूयागुंसं च भगं कुरु यामाहरज्जमरग्निश्रद्धायै कामायान्यै इमां दावगुणक्येऽहं भगेन सह वर्चसा बृहत्सामक्षत्रभृद्वृद्धवृक्ष्यं दृष्टिभोजशुभिदमग्रवीरम् इन्द्रस्तोमेन पञ्चदृहेण मध्यमिदं वातेन सकरेण रक्षीं वामकरे कङ्कणं मध्यात् रक्षाबन्धमुहूर्तस्मुहूर्तोऽस्तु एतत्सुमुहूर्तकाले सूर्यादीनान्वानां ग्रहाणामत्यन्तानुकूल्यता बलसिद्धिरस्तु आरोह शोभयन्ति मुखं मम मुखमोहं गुरु यामाहरज्जमलग्निश्रद्धायै कामायान्यै मां रावणस्येऽहं भगेन सह वर्चसा ोर्मध्ये मृच्छन्नवडनं मध्वा
सकलजगदानन्दकारणाय कन्यादानकाले महासङ्कल्पमन्त्रपठनं करिष्ये. ॐ श्रीमन्महादेवदेवेश्वरस्य भगवतः सच्चिदानन्दविग्रहस्य परब्रह्मणः सकलजगदुपादानभूतविराड्रूपाधिष्ठितसलसद्विलक्षप्रपञ्चवाक्याभ्यन्तरपरिपूर्णस्य नित्यनिर्दिशयानन्दकन्दलश्रीशैलकलाकृसिंहासनमध्यमध्यासीनस्य श्रीमल्लिकार्जुनदेवस्य राजधानीधस्रेशमुख्यतमे कनकरजलवज्रवैढूर्यनीलगोमेधिकवृषलाकमरकमाणिक्यस्फटिकादिव्यजगरैपरिवृते श्रीवेङ्कटाचलहेमकूटहरिहरमाहेश्वरादितीर्थराजप्रवृते त्रिपुरान्तकजोतिसिद्धपटालम्बरीवमामेश्वराख्यदिविदुर्दारोपशोभिते वेलेश्वरस्कन्दसोमेश्वरप्रसूनादसङ्गमेश्वराद्विपद्वारोपशोभिते प्रतिद्वाराधिष्ठतवेरमाहेश्वराचारुकुम्भिणिकुम्भादिद्वारपालकोपशोभिते सनकसनन्दनसनत्कुमारसनत्सुचारकपिलादिव्ययोगवृन्दोद्भासिते भृगुवत्रिवामदेवपराशरव्यासागस्य गौतमवशिष्ठविश्वामित्रकश्यपभरद्वाजपर्वतनारदपालघिल्यादिवनितपोवनसमालङ्कृते सकलनदीसङ्गमगङ्गोत्तुङ्गतरङ्गमङ्गलमहाशृङ्गोपशृङ्गारिते ब्रह्माधिष्ठितदेवतायतमपशोभिते सारङ्कारिणपालङ्गजम्बुकेश्वरहोबलकप्तमल्लिकार्जुनब्रह्मेश्वरसिद्धेश्वरादिव्यस्थानोपशोभिते लावुकवराहभीमशङ्खचक्रचन्द्रसूयभैरवमल्लिकामृतरसायनमहानन्दीविभूत्यादिविवस्करणीधस्त्रपरूर्दे चतुर्द्वारवृषभकेतरवर्णगणारसिंहबलसिद्धसाधकसमन्विते भास्वत्नेन्धनपाशानवालुकादिव्यज्योतिप्रकाशिते शिलाधारस्वरूपशिवलिङ्गदेवताङ्कृते त्रिपुराभ्रमराष्टकमहायोगिन्यादियोगपीठस्य दाक्षायिनीपरिवृते कदलीवनविराजिते पुरुहूतानिलयमयादुधानवरुणवायुकुबेरीशानाद्युष्टलोकपालकपरिवृते सकलसुरासुरकिन्नरकिम्पुरुषगरुडगन्धर्वगणाध्याजिते त्रिंशद्योजनविस्तीर्णस्य श्रीशैलशिलोजितप्रदेशे श्रीमन्मल्लिकार्जुनभ्रमराम्बात् त्रिपुरान्तकनीलकण्ठदिव्यश्रीगुरुलिङ्गसन्निधौ ब्रह्मरविष्णुरुद्राक्षश्रीगिरित्रयमध्ये दक्षिणामृतगोवलयाकारकूर्मपीठपर्यन्तम् अस्याः पादालगङ्गायाः पूर्ववाहिन्याः पश्चिमकूटे षट्कोणमध्ये शङ्खतीर्थचक्रतीर्थनारसिंहतीर्थयमुनासरस्वती भोगवती नमनदीसङ्गमे कूर्माधिष्ठिताधारशक्त्यानन्दशक्तिसहितशेषा हि सत्त्वकलपर्वतादिष्टदिग्गजो परिपतिष्ठितस्य कमठकर्कटपादेन डुण्डुपमण्डूकतिमिति मिङ्गलादिघोरजलजलसङ्घसम्भ्रमकल्लोलमल्लिकास्थापितमहाभेणशङ्खचुक्तिमुक्ताभरणानार्तविराजते वेलाञ्छितजलनिधिमेखलावलितसर्वम्धक्रमध्यस्तमहामेरुणकदक्षिणदिग्भागे सर्वपर्वतसार्वभौममन्दरमहामेरुणकदक्षिणदिग्भागे सर्वपर्वतसार्वभौममन्दरमहामेरुणघ्रशिखशिलादर्शिपुत्रपर्वतपोमहात्मनेन सोममुनिपुत्रपोविशेषेण चन्द्रगुप्तनिरुपसम्भ्रमचन्द्रादिकन्यापुष्पप्रदानेन युगयुगसहस्रेषु ब्रह्मरविष्णुरुद्रादि त्रयत्रिंशत्कोटिदेवतासान्निध्येन च विराजिते शिखरेश्वरः टकेश्वरखण्डासिद्धेश्वरखण्डिकासिद्धेश्वर एकरात्रिसिद्धेश्वरः जलसिद्धेश्वरसारङ्गसिद्धेश्वरकिन्नरेश्वरकोटिशङ्करेश्वरकोटलिङ्गादीनां मल्लिकाकुण्डमनोहरकुण्डसरस्वतीकुण्डसूर्यकुण्डचन्द्रकुण्डशङ्खकुण्डचक्रकुण्डलावुककुण्डवराहकुण्डप्रयागकुण्ड भीमकुण्ड ब्रह्मकुण्ड विष्णुकुण्ड रुद्रकुण्ड विभूतिकुण्डमोक्षकुण्डादीनां रुद्रपादपितृपर्वतयमगोणाक्षयवटसमेत पातालगङ्गान्तरसलिलालिङ्गितोभयपुलालङ्कुलवाटिका भुवनमध्ये सुरगरुडोरकिन्नरकिम्पुरुषाप्सरो दम्पती सम्पादितवेणुवीणाकर्णगीतानादप्रबन्धसुस्वरमधुरगीतविशुदवनभिरुवनशृङ्गारवन बदरीवनकदलीवनकरवीरवरकनिकारवनादिवसव्यवनानां भृगुणारदादिस्थानानां उदयदालनक्षत्रदालचन्द्रदालसूर्यदालादिश्रीशैलजगर्धाकारीणाम् अदृश्यादृश्यवशिचमत्कारपरकाय प्रवेशायस्तम्भाग्निस्तम्भजरस्तम्भखड्गस्तम्भाञ्जनाव्योषधीनां साधकजनना प्रच्छन्न विशल्यकरणिसौवर्णिकरणिसन्धारकरणिसञ्जीवकरण्याव्यमूलकारीणां नारसिंहबलनाडिकाबलचण्डिकाबलचेडिकाबलपन्नकभिलभैरवबलवृषभबलकेजरबलपादायबलादमस्तबलादीनां कल्पतरुकामधेनुचिन्तामृस्पर्शवेदिहेमरततुनाकाष्ठजोषिधरधादीनां शतकोटिदिव्यलिङ्ग अष्टकोटियाकाशलिङ्ग कोटिस्वयम्भूलिङ्गादीनां अर्धनारीभ्रमापरमेश्वरी मुख्यशतकोर्महाशक्तिस्थानानां अरुणोदयतमनोदयसङ्गममाध्याह्निकसायङ्काल अर्धरात्रिकालशिवबोधफलादीनां शाखाहारफलाहारवृक्षोपवासवृक्षोपवास ऐनोपवासमासोपवासवृक्षोपवासफलादीनां
Nandeshwar Bhringeshwar Jandeshwar Virabhadreshwar Ashtadikpadak Sri Girishwar Dhinnidhane Srimat Parvat Bhurvat Bharat Vrandaka Dakshinat Bharat Jyotisiddhavar Pratishitvar Alambayivar Brahmeshwar Uttarat Bharat Umameshwar Sultvar Vrat Bharanam Nishadahemakotamjhadaranam Dakshinatikbhage Vrayadarsyotarikbhage Brahmagiri Vishnugiri Rudragiri Gritte Madhye Dakshinatakavayagar Munyakshetre Srisailam Mahakshetre Kalyanamandape Valli Devasena Samedho Parvanyeshwar Swami Devarajandho Asmina Vartamane Vivaharganandramane Shvasti Sri Vikaranama Sammatsre Rakshulayane Varasharatu Shravanamashe Shukla Vakshe Ashtamyam Vadraha Vadrastu Burahas Padivasare Shubhanakshetre Shubhayoke Shubhakarane Pungarje Sharavittayam Shubhadho Asi Jumanasya Akshadul Chetro Patkoni Asmakamanukundi Nishaman Asthitashapur Vesham Dashapare Shammatvam Shyanam Matvam Shyanam Sarvesham Vitrunam Narakadutti Rishashvata Sadashivaloke Nivasadityardham Tulai Surya Mandala Pariyandun Kudrashir Varashastravadhani Eke Kidilapakashakramena Sarvarasyapakarimitaka Leshadashivaloke Nivasadityardham Yavai Chandra Mandala Pariyandun Kudrashir Varashastravadhani Eke Kayavapakashakramena Sarvarasyapakarimitaka Leshadashivaloke Nivasadityardham Yavai Chandra Mandala Pariyandam Kudrashir Varashtravadhani Ike Givapakarakramena Sarvarasyapakarimadakale Sadashivaloke Nivasityardham Masir Dhomandala Pariyandam Kudrashir Varashtravadhani Ike Kamashapakarakramena Sarvarasyapakarimadakale Sadashivaloke Nivasityardham Shivasya Salokya Samipya Sarukya Sahitya Siddhyardham Karana Kamokta Prakarena Salam Kudrashinyodha Kanyadana Mahangarishya Kanyangana Kasambanna Kanaka Bharanir Dham Dasyami Shambhavetubhyam Shivaloke Jigishaja Kanye Vagdo Bhuja, Kanye Medivar, Sujo, Kanye Medo Bhuja, Tadana, Mokshama Pujadu, Vishwambara, Sarabhuda, Sakshinya, Sarvadevda, Imang, Nyam, Dasyam, Vakdaram, Dharna, Ivi, Imang, Nyam, Sarangulam, Sadhim, Shila, Zim, Devre, Humre, Cham, Dharmagama, Dazitaye, Dusagravarindango, Brahmane, Vishmambudo, Nira, Varanaparan, and the Jilaga, Sarvadeva, Gotra, Bhavasya, Vishwambara, Hironatri, Chidusagara Pariyandanga Brahmane Vishmambhudo Parananda Jidaka Sarvasadeva Gotra Dhavasya Parabrahma Sarvana Pautri Chidusagara Pariyandanga Brahmane Vishmambhudo Parananda Jidaka Sarvasadeva Gotra Dhavasya Kashyapa Sarvana Putri Chidusagara Pariyandanga Brahmane Vishmambhudo Parananda Jidaka Sarvasadeva Gotra Dhavi Akhila Bhunadishwari Sri Valli Namni Ganyam Chidusagara Pariyandanga Brahmane Vishmambhudo Bhargava Shivana Punvana Aurava Jamalakya Panjarhi Parvaran Madhu Srivatsa Gotra Dhavasya Yudhava Sharmano Natri Chidusagara Pariyandanga Brahmane Vishmambhudo Bhargava Shivana Punvana Aurava Jamalakya Panjarhi Parvaran Madhu Srivatsa Gotra Dhavasya Madhava Sharmano Pautri Chidusagara Pariyandanga Brahmane Vishmambhudo Bhargava Shivana Punvana Aurava Jamalakya Panjarhi Parvaran Madhu Srivatsa Gotra Dhavasya Indra Sharmana Putri Chidusagara Pariyandanga Brahmane Vishmambhudo Bhargava Shivana Punvana Aurava Jamalakya Panjarhi Parvaran Madhu Srivatsa Gotra Dhavi Akhila Bhunadishwari Sri Devasena Namni Ganyam Chidusagara Pariyandanga Brahmane Vishmambhudo Niravarana Paranda Prasiva Gotra Dhavasya Shiva Sharmana Natri Chidusagara Pariyandanga Brahmane Vishmambhudo Niravarana Parananda Prasiva Gotra Dhavasya Sivajava Sarvana Pautraya Chidusagara Pariyandanga Brahmane Vishmambhudo Niravarana Parananda Prasiva Gotra Dhavasya Maheshwara Sarvana Putraya Chidusagara Pariyandanga Brahmane Vishmambhudo Niravarana Parananda Prasiva Gotra Dhavasya Akhila Bhunadishwaraya Sri Srisaila Kshetranathaya Sri Subramanyeswara Swami Harmane Varaya Tujyam Pradadhattakarmadhyat Prajivavayami Svastir Prajivajanam Devasyatvasavidu Prasaveshvino Arbahubhyam Bhushnostabhyam Madhaknami Vajatva Varuno Nirdevadakshane Prajavadayaganyam Enam Urdhattamasya Majodhatre Vajomakyavadakshane Idam Gasmada, Kamaya, Kamoda,
ध्वन्द्वैन्द्रश्चाग्निश्चराष्टन्धारयदान्ध्रुवं ध्वन्द्रुवेण हविषाः तस्मै देवाधिप्रवन्नमयञ्जब्रह्मणस्पतिः खाद्भ्यें मृणावृद्भ्यें बृहत्ते अम्रावत्रघ्नेन लक्ष्म्यं दामस्येधिवदस्व घोरयक्रवृग्नेवाभ्यस्मणाः ीवधोर्देवतामाद्योनाभिन्नाभवद्विपदे हिंजतिष्ठदे अयं मुहूर्तस्मोत्काले सूर्यादिनात्मानां प्राणात्मनाभूयदाभलविद्युरस्तु एतत् लग्नाष्टकजो निगाण भित्वा श्रीमन्मोदकदन्तपाशपरशोणहस्ते सुदुर्भेदो भक्तानां हृदयष्टकार्यबलधत्रीसिद्धिविघ्नेश्वरः शुद्धस्पन्निभप्रसन्नवदनकृष्णाजनासङ्कृतौ गौरीगर्भदमुद्भवस्थभोगाङ्कुर्यात् सदा मङ्गलं सावधानास् मुहूर्ते सावधानास्तु लग्ने सावधानात् भूदेशः परमेश्वरः पशुपतिर्भूतिप्रियः शङ्करः कारुण्येकनिधिक्लान्तिकलामौलिर्गुणाम्बोनिधिः वामाङ्गे हिमवद्गिरीश्वरसुधाङ्गाकवृद्धीश्वराः कल्याणोत्सवतत्परस्य भोगाङ्कुर्यात् सदा मङ्गलम् सावधानास्मुहूर्ते सावधानास्लग्ने सावधानात् ईशाद्धाङ्गनिवासिनी पशुपतेरानन्दसंवर्धिनी कल्याणी गिरिनायकप्रीता गौरी भवानी शिवा श्रीपञ्चाक्षरमन्त्रपाणरथकात्याजने पावने शैवानन्दमयाकृतस्सभोदाङ्गुयात् सदा मङ्गलं सावधानास्मुहूर्ते सावधानास्लग्ने सावधानात् श्रीकण्ठानरनेत्रसम्भवरत्कोप्रतापोद्भवः शूरस्तामसदक्षयज्ञसमयेन दीक्षदक्षंशुरान् शौर्येणाहृतव्यशत्रुयश्रीवीरभद्रेश्वरः कल्याणोत्सवत्परस्सभोदाङ्गुयात्सदामङ्गलम् सावधानास्मुहूर्ते सावधानास्लग्ने सावधानसेनानीश्वरपूजिताङ्गिहोलि श्रीकार्तिकेयाक्वयः शूरस्तामसदारकादिधनुजो दीर्घप्रतापो महान् श्रीगौरीहृदयानाम्बुजनिकारानन्दसंवर्धितः स्कन्दसुन्दरजन्मुखसभोदाङ्गुयात् सदा मङ्गलम् सावधानास्मुहूर्ते सावधानास्लग्ने सावधानश्रीमज्जक्ष्मीश्वरसुधामन्दाकिनी पावने गौरीवल्लभमस्तकोद्भवजराजूटाङ्गरङ्गस्थिताः पुण्यात् पावयाहत्रिपथगद्भागीरथी गौतमे सा गङ्गा परमादरेण भवदाङ्गुयात् सदा मङ्गलम् सावधानास्मुहूर्ते सावधानास्लग्ने सावधान रत्नालङ्कृतहेमविद्युत्कल्याणसन्धादिने श्रीरामशुद्धिराजराजरूपन्दीशनन्तीश्वरः वीणावाद्यविशारदपशुपतिगम्भीरकण्ठस्वनः कल्याणोत्सवप्रस्थभोदाङ्गुयात्सदामङ्गलम् सावधानास्मुहूर्ते सावधानास्लग्ने सावधान दिग्वासो स्वरदैत्यक्षकरुणैः सिद्धैः सदा सेवितः सर्वज्ञाच्युतकार्यकारणवशाज्ञाप्रसन्नादनः क्षेत्रे शशिरेन्द्रियाणि वरोवर्योगीश्वरो भैरवः ज्ञानानन्दमयाकुलस्सभुराङ्गुयात् सदा मङ्गलम् सावधानास्मुहूर्ते सावधानास्लग्ने सावधान स्वस्यष्टाशीतिसहस्राणां विशुगुरुदैवत्यानां पाकशासनयमनियमासनप्राणायामप्रत्याहारध्यानाधानसमाद्यष्टाङ्गयोगनिरतैः वसिष्ठवालकल्यविश्वामित्रदक्षकात्यायन कौण्डिन्यगोतमाङ्गीरसपराशरव्यासवाल्मीकशुकशौनकभरद्वाज सनकसनन्दन सनत्कुमार सनत्सुजातकपिलतधीति सानन्दनारदादिमुख्यमुनीनां ब्रह्मणचतुर्मुखानां परमेश्वरस्य पञ्चमुखानां कुमारस्वामिनः षण्मुखानां सप्तद्वीपानाम् अष्टवसूनां नवब्रह्मणानां दशयोगीश्वराणाम् एकादशरुद्राणां द्वादशादित्यानां त्रयोदशमुनीनां चतुर्दशभुवनानां पञ्चादशाधिपानां षोडशकलानां श्रीनन्दिनाथाक्षयविरकवीरभद्राक्ष वृन्दावरुणदुर्गरेणुकगोकर्णगजकर्णजयकर्णजतुकर्णशूलकर्णखण्डाकर्णाद्यष्टादशप्रमुखगणानां ज्योतिषशास्त्राद्रेकारणवांशद्वादशांशत्रिंशदशांशकानां निरन्तरमानुकूला अस्य स्वस्ति सर्वे ग्रहाः शुभ एकादशस्थानभरदा वरदा सुमुहूर्ता सुप्रसन्ना वरदा भवन्तु जय हर नमः पार्वतीपदये हर हर महादेव हर गुरुदेवङ्गणविशेषविशिष्टायां शुद्धौ श्रीपरमेश्वरुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं श्रीवल्लीदेवधिनासमेसुपरमनेश्वरस्वामिलीलाकल्याणमहोत्सवाख्ये गमने आदौ माङ्गल्यदेवतापूजां च करिष्ये सर्वमङ्ग
Mangalamangalye Shive Sarvadharge Sharanye Trimge Devanarayanamostude Mangalye Devadabhyo Namaha Dhyajami Arahayami Asanamarpajami Padayoh Padinharpajami Hastayoh Arginharpajami Mukhe Shuddhajamharpajami Sanapajami Om Aboishthamyo Hustana Urjedhadana Maherana Yirakthuhe Yovashvatamorhastasya Bhaje Dehana Usadirva Madana Sparangamavai Sikshuja Irmadha Apo Janidhadana Shuddhodaka Snanamharpajami Snanandro Shuddhadamharpajami Abhivastra Asudhananyarjavadeno Sudhuka Pujamana Abhijandra Bhartaveno Hrinya Bhishvanathuno Devadolama Vastra Dhokshananharpajami Yajnopavedam Param Vitramrjavadeya Sahajambarasta Adhu Ayushyamagriyam Vadamunjusabhrin Yajnopavedam Paramustejaha Yajnopavedam Dhokshananharpajami Kandhatvarandura Dharishantipushtangrihinim Ishvaregum Sarvabhudanandamihopvaye Shriyam Shri Gandhandharayami Ajane Devrajane Durvarohandukshpinihim Adachapandari Ekanasamatrasya Grahayame Alangaranartham Avaranadhurdrakshade Pushpai Pudayame Om Bhavasya Devasya Patne Namaha Om Jarvasya Devasya Patne Namaha Om Ishanasya Devasya Patne Namaha Om Vashupadair Devasya Patne Namaha Om Rudrasya Devasya Patne Namaha Om Ugrasya Devasya Patne Namaha Om Bhimasya Devasya Patne Namaha Om Mahato Devasya Patne Namaha Nana Madhyaparivala Patrushpanaharpajami Dhubamagravajami Deepandrasayami Dhubadevanandrum Siddhajavanimharpajami Naivedyam Om Bhurbhavasvaha Datsasarvare Nimbhargo Devasthimhi Dhyoyan Pujodhyadhu Satyan Vartena Parhinjami Vrushto Vrta Vastaranam Dhuvudarardham Godhu Vishtu Sajitranirvedyami Om Pranayasvaha Vanayasvaha Om Jnanayasvaha Om Dhanayasvaha Om Samanayasvaha Om Brahmanayasvaha Madhye Madhyam Dhuvaniyam Dhuvarpajami Hasto Prakshalayam Vado Prakshalayam Ukhe Shuddhajamaniyam Dhuvarpajami Nirajanam Om Hrindyavatram Madho Purnam Dhadi Madhavyo Dhani Dhegadha Brahmada Upahardi Dhegadheva Ijamana Yusdejo Dhadhari Purananda Nirajanam Drashyam Nirajanam Drom Shuddhadi Mahapajami Mahaparvati Padaye Harahar Mahadi Vahara